ഹരി ഓം നാരായണീയം ദശകം ഒന്ന് ഭഗവാന്റെ സ്വരൂപവും മാഹാത്മ്യവും സാന്ദ്രാനാവബോധാത്മകമനുപമിതം കാൽദേശാവതിഭ്യാം നിർമക്തസഹസ്രേണ നിർഭാസ്യമാനം अस्पष्टं दृष्टमात्रे पुनरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भातिसाक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम् एवं दुर्लभ्यवस्तुन्यभिसुलभतया हस्तलब्धे यदन्यत् तन्वा वाजातिया वा भजति भदजनक्षुद्रदैव स्फुटेयम् एते तावद्वयं तु विश्वपीडापहत्यै गुरुपवनपुरादीशमेवाश्रयाम स त्वं यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते बभुरिति श्रूयते व्यासवाक्यं तत्स्वच्छत्यादि चादितपरसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहेते निष्कम्बे नित्यपूर्णे निरवधिपरमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिस्सुभगतमे निर्मलब्रह्मसिन्तौ कल्लोलोल्लासतुल्यं खलु विमलतरं स कस्मान्नो निष्कळस्त्वं सकल इति भजस्त्वत्कलास्वे बभूमन् निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्याम् तेनैवो देदिलीना प्रकृतिरसदिकल्पाभिकल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोदायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि स्वमहिमविभवाकुण्टवैकुण्ठरूपम् േ പ്രത്യഗ്രധാരാദരലളിതകലാവലി കളിഗാരം ലാവണ്യസൈസാരം സുഹൃതിജനദൃശാന് പൂർണപുണ്യവതാരം ലക്ഷ്മിശങ്കലീലി നമുത സ്യന്തസന്തോഹമന്ത് പപുരനുകലൈ മാരുതാഥ कष्टा ते सृष्टिचेष्टा बहुधरभवगे दावहा जीवभाजामित्येवं पूर्वमालोचितमजितमया नैवमद्याभिजाने नो नोचे जीवा कदं वा मधुरतरमिदं त्वत्त्वपुचित्रसार्ध्रं नेत्रैः श्रोत्रै च पीत्वा परमरससुताम्बोधिपुरेरमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्थैरनभ्यर्तिदानाभ्यर्थान् कामानजस्रं पिदरसि परमानन्दसान्द्रां गतिं च इत्थं निःशेषलभ्यो निरवधिकपलपारिजातो हरे त्वम् क्षुद्रं तं शक्रवाणी द्रुममभिलषदिप्यर्थमर्थिप्रजोयम् कारुण्यात् काममन्यं ददधि खलु परे स्वात्मदस्त्वं विशेषादैश्वर्यादीशदेने जगति परजने स्वात्मनोऽपिश्वरस्त्वम् ത്വയുചൈരാരമന്തി പ്രതിപദമധുരേ ചേതനസ്ഫീതാഖ്യം ചാത്മാരമ ഏതുലഗുണഗണര് നമസ്തേശ്വര്യം ശങ്കരാധീശരവിനിയമനം വിശ്വതേജോഹരണ തേജ സംഹാരീര്യം വിമലമപിയശോ നിസ്പൃഹൈച്ചോപഗീതാ സദാ ശ്രീരഖിതസിന് സങ്കർത്തവാസിന് മുരഹര ഭഗവ്യശ്രയോ सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्दः